अथ श्रीपुरुषसूक्तम् हरिः ॐ सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहते एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दाग्गुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचोभयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हिखि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे यत्पुरुखं व्यदधुः कतिदव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षग्गु शीर्ष्णौ द्यौः समवर्तत पद्भ्यं भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन् जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रीः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुम् जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजितपूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्ल यजुर्वेदीय पुरुषसूक्तम्। ओं तत्सत् श्री विष्णवे अर्पणमस्तु। अथ श्री पुरुषसूक्तम् हरिः ॐ सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहते एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे
छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हि क्षिप्रौक्षन् पुरुखञ्जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्याग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन्न जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रीः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजित्र पूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्लयजुर्वेदीय पुरुष सूक्तम्। ओम तत्सत् श्री विष्णवे अर्पणमस्तु। अथ श्री पुरुष सूक्तम्। हरिः ओम सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहते एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हि क्षिप्रौक्षन् पुरुखञ्जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्याग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन्न
जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रेः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजितपूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्लयजुर्वेदीय पुरुष सूक्तम्। ओम तत्सत् श्री विष्णवे अर्पणमस्तु। अथ श्री पुरुष सूक्तम्। हरिः ओम सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहते एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विक्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचोभयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हिखि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः कतिदव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्याग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन् जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रेः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजितपूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्लयजुर्वेदीय पुरुष सूक्तम्। ओम तत्सत् श्री विष्णवे अर्पणमस्तु। अथ श्री पुरुष सूक्तम्। हरिः ओम सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहते
एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हि क्षिप्रौक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्याग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन् जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रीः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजत्र पूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्लयजुर्वेदीय पुरुषसूक्तम्। ओं तत्सत् श्री विष्णवे अर्पणमस्तु। अथ श्री पुरुषसूक्तम्। हरिः ॐ सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् ऊतामृतत्वस्येषानो यदन्नेनातिरोहते एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हि क्षिप्रौक्षन् पुरुखं जातमग्रतः
तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पदव्याग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगु शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन् जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रीः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजत्रपूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्लयजुर्वेदीय पुरुष सूक्तम्। ओम तत्सत् श्री विष्णवे अर्पणमस्तु। अथ श्री पुरुष सूक्तम्। हरिः ओम सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात् सभूमिग्गुं सर्वतस्पृत्वात्यतिष्ठदसाङ्गुलम् पुरुख एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहते एतावानस्य महिमातो ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुखः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्यांश्च जे तस्माद्यज्ञात् सर्वहूतरेचः सामानि जग्निरे छन्दाग्गुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचोभयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तञ्जग्नं बर्हिखि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पदव्याग्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगु शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रान्तथा लोकान् अकल्पयन् जत्पुरुखेण हविखा देवा जग्नमतन्वतः वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धवेः सप्तास्यास्तन्नपरिधयस्त्रीः सप्तसमिधः कृतः देवा यद्यज्ञं तन्वाना अबध्नन् पुरुखं पशुं
जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्तजित्रपूर्वे साध्याः सन्ति देवाः। जय जय श्री शुक्ल यजुर्वेदीय पुरुष सूक्तम्। ओम तत्सत् श्री विष्णवे अर्पणमस्तु।